नमो नमः। अहम् अधुना भवान्यष्टकम् इत्यस्य सप्तमम् अष्टमं च श्लोकद्वयं प्रस्तौमि। विवादे विषादे प्रमादे प्रवासे, विवादे विषादे प्रमादे प्रवासे, जले चनले पर्वते शत्रुमध्ये, जले चनले पर्वते शत्रुमध्ये, अरण्ये शरण्ये सदा मम प्रपाहि, अरण्ये शरण्ये सदा मम प्रपाहि, गतिस्त्वं गतिस्त्वं तुमेता भवानि, गतिस्त्वं गतिस्त्वं तुमेका भवानि, अनाथो दरिद्रो जरारोगयुक्तो, अनाथो दरिद्रो जरारोगयुक्तो, महाक्षीणदीन सदा जाड्यवक्त्र, महाक्षीणदीन सदा जाड्यवक्त्र, विपत्तो प्रविष्ट प्रणष्ट सदाहम्, विपत्तो प्रविष्ट प्रणष्ट सदाहम्, गतिस्त्वं गतिस्त्वं तुमेका भवानि, गतिस्त्वं गतिस्त्वं तुमेका भवानि, गतिस्त्वं गतिस्त्वं तुमेका भवानि, गतिस्त्वं गतिस्त्वं तुमेका भवानि, गतिस्त्वं गतिस्त्वं तुमेका भवानि। विवादे विषादे प्रमादे प्रवासे, जले चानले पर्वते शत्रुमध्ये, अरण्ये शरण्ये सदा मम प्रपाहि, गतिस्त्वं गतिस्त्वं तुमेका भवानि, अनाथो दरिद्रो जरारोगयुक्तो, महाक्षीण दीन सदा जाड्य वक्त्र,
विपत्तौ प्रविष्ट प्रणष्ट सदाहं विपत्तौ प्रविष्ट प्रणष्ट सदाहं गतिस्त्वं गतिस्त्वं तुमेका भवानि तुमेका भवानि गतिस्त्वं गतिस्त्वं तुमेका भवानि गतिस्त्वं गतिस्त्वं तुमेका भवानि तुमेका भवानि। श्रीमता शंकराचार्येण परमेश्वरीं परमेश्वरी माता दुर्गा प्रार्थिता। हे मातः विवादे विवादः भवतु, विशेषेण वादः भवतु, तर्कः भवतु अथवा कलहः भवतु, सर्वत्र एव अहं भवतीनां शरणे गच्छामि। विषादे दुःखं भवतु, प्रमाद किङ्कर्तव्यविमूढता भवतु, किङ्कर्तव्यविमूढता भवतु, प्रमादः भवतु, विस्मरणं भवतु, प्रवास विदेशगमनं भवतु, सर्वदैव भवति एव अस्माकं गतिः। जले भवतु, जलयात्रासमये भवतु, जलस्नानसमये भवतु, जलवर्षणसमये भवतु, सर्वत्र जलपानसमये भवतु, सर्वत्र भवान् जलमध्ये अस्माकं रक्षां करोतु इति। चानले अनलं यत्र कुत्रापि भवतु, अनलः यत्र कुत्रापि भवतु, अनले यदि अहं प्रपीडितः तदा तत्रापि मां रक्षतु इति। पर्वते शत्रुमध्ये पर्वतोपरि पर्वतमध्ये पर्वतारोहणे पर्वतावतरणे यत्र कुत्रचित् पर्वतसम्बन्धी बाधाविघ्नः भवतु नाम तत्रैव हि मातः अस्माकं रक्षां कुरु। शत्रुमध्ये यदि अहं शत्रूणां मध्ये वसामि, शत्रूणां मध्ये गच्छामि, शत्रूणां मध्ये तर्कं वितर्कं करोमि, धर्मालोचनां करोमि, तदा एव शत्रूणां मध्ये भवति एव अस्माकं शरण्या। भवतीं विहाय मम न अन्य कापि शरण्या। अरण्ये भवतु, दुर्गमं जङ्गलं भवतु, यदा वयम् एकाकिनः गच्छामः जीवनं हिंसकपशुभिः विपद्ग्रस्तं भवति, तत्रैव भवति एव अस्माकं शरण्या। शरण्ये सदा मां प्रपाहि। अहं भवत्याः शरणं गच्छामि, मां पुनः पुनः पाहि इति। विभिन्नासु अवस्थासु रक्षार्थं देवी प्रस्तूयते, अतः प्रपाहि शब्दस्य प्रयोगः बहु सुन्दरः। पुनः पुनः पाहि, प्रकर्षेण पाहि, सुन्दररूपेण अस्माकं रक्षां कुरु, यथा अस्माकं विघ्नं न भवेत्। पुनश्च अनाथो दरिद्र, मम कश्चित् नाथः नास्ति, अनाथः अस्मि, असहायः अस्मि, भवति एव मम नाथस्वरूपिणी, मम
प्रभृतेन भवती अस्माकं रक्षां कुरु। दरिद्रः दुःखेन पीडितः, दारिद्र्येण पीडितः अस्मिन् दारिद्र्ये अस्माकं रक्षां कुरु इति। जरारोगयुक्तः जरया पीडितः, रोगेण पीडितः अहम् अस्मि, जरायाः मां पाहि, रोगात् मां पाहि इति। महाक्षीणदिनः, अहम् अतीव क्षीणतनुः अस्मि, दारिद्रत्वात् क्षीणतनुं धारयामि। दरिद्रः समीपे किमपि नास्ति, नास्ति धनं, नास्ति वैभवं, भवति एव अस्माकं धनं वैभवं। सदा जाड्यवक्त्रः, सदैव जराभिः जरया जीर्णः अहम् अस्मि, जाड्येन ग्रस्तः अहम् अस्मि, मां दुःखात् पाहि इति, जरायाः पाहि इति। विपत्तौ प्रविष्टः, अनुक्षणं वयं विपत्तौ प्रविशामः, विपत्तौ वयं नष्टं गच्छामः, अधोगतिं गच्छामः। शरणं चेत् भवति भविष्यति, तर्हि विपत्तिः अस्माकं किमपि कर्तुं न शक्ष्यति। भवत्याः सहायतया वयं विपदः मुक्ताः भविष्यामः, विनाशात् अस्माकं सुरक्षा भविष्यति। ईदृशैः शब्दैः माता देवी अम्बिका शङ्कराचार्येण स्तुता अस्ति। श्रीदेवी भवती अस्माकमपि शरण्या, अस्मभ्यं शरणं यच्छतु, अस्माकं मुक्तिं यच्छतु, अस्माकं सर्वं यच्छतु इति यत् भक्तस्य कृते समुचितं भवति चिन्तयति। बहु सुन्दरतया शङ्कराचार्येण मातुस्तुतिः भवानीस्तुतिः प्रस्तुता। इति श्रीमद्शङ्कराचार्यकृतं भवान्यष्टकं सम्पूर्णं। नमो नमः।